नमस्कार मित्राणि शुभसन्ध्या। संस्कृतशिक्षणपद्धतीनां सम्पर्के एकस्य नूतन अभ्याससत्रस्य सम्प्रति आयोजनं कृतवन्तः। अत्र वयं पश्यामः संस्कृतभाषा अध्यापनार्थं यः पद्धतयः सन्ति तेषाम् उपरि एव चर्चां कुर्मः, प्रश्नोत्तराणाम् एव अभ्यासं कुर्मः। बहूनां निवेदनमासीत् यद् व्याकरणसम्बन्धीयकक्षा अपि कुर्वन्तु इति। अतः अद्य 9:00 एव सायं व्याकरणसम्बन्धीयप्रश्नाः एव भविष्यन्ति। 9:00 अवश्यमेव पश्यन्तु एव। सम्प्रति संस्कृतशिक्षणपद्धतीनां सम्पर्के प्रश्नानामेव चर्चां कुर्मः एव। प्रथमप्रश्नः अस्ति, शिक्षणपद्धतिः तु शिक्षणपद्धतयः सन्ति, पुनश्च मनोवैज्ञानिकसम्बन्धात् अपि केचन प्रश्नाः सन्ति, इतोपि परीक्षणमूल्याङ्कनसन्दर्भात् अपि प्रश्नाः सन्ति एव। प्रथमं प्रश्नं पश्यन्तु, निबन्धात्मकपरीक्षा अपेक्षया का परीक्षा विश्वसनीया कथ्यते? परीक्षणमूल्याङ्कान सम्पर्क नाम सन्दर्भात् प्रश्नः अस्ति। निबन्धात्मकपरीक्षा अस्ति, पुनश्च परीक्षणं द्विविधम् अस्ति। किञ्चित् स्पष्टतां करोमि एतस्मिन् विषये, यतोहि एतत् सत्रं न स्वीकृतवान्। परीक्षा द्विविधा भवति, एका अस्ति लिखितपरीक्षा, अन्या एका भवति मौखिकपरीक्षा। लिखितपरीक्षा अपि द्विविधा भवति, एका अस्ति लिखितनिबन्धपरीक्षा, अन्या एका भवति वस्तुनिष्ठपरीक्षा। तथैव मौखिकपरीक्षा अपि द्विविधा भवति, एका अस्ति शलाकापरीक्षा, अन्या एका अस्ति साक्षात्कारः। सम्प्रति शलाकापरीक्षां यदि वयं त्यजामः, अन्याः परीक्षाः एव प्रचलन्ति एव। शलाकापरीक्षा केवलं संस्कृतक्षेत्रे एव परिदृश्यते, अन्यशास्त्रेषु अपि दृश्यते, नास्ति इति न। अतः अत्र प्रश्नं करोति, लिखितनिबन्धपरीक्षा अपेक्षया का निबन्धपरीक्षा इत्युक्ते लिखितनिबन्धपरीक्षा अपेक्षया का परीक्षा विश्वसनीया कथ्यते? वस्तुनिष्ठपरीक्षा, भाषणपरीक्षा, साक्षात्कारपरीक्षा, लिखितपरीक्षा। पश्यन्तु, इदानीम् अस्माकं औसष्टि परीक्षा अथवा CST परीक्षा भवति, तत्र कीदृशाः प्रश्नाः भवन्ति इत्युक्ते परीक्षार्थं वस्तुनिष्ठपरीक्षा प्रश्नाः एव भवन्ति। तत्र बहुविकल्पाः भवन्ति, तेषु एकं चयनं कृत्वा लेखनीयं। सर्वत्र यत्र कुत्र भवन्तः पश्यन्तु, SSB मध्ये पश्यन्तु, UGC नेट् मध्ये पश्यन्तु, UPSC मध्ये प्रिलिम्स् मध्ये पश्यन्तु, सर्वत्र एव एतादृशी परीक्षायाः आयोजनमेव भवति एव। इत्युक्ते वक्तुं शक्नुमः, निबन्धपरीक्षा अपेक्षया वस्तुनिष्ठपरीक्षा एव अत्यन्तविश्वसनीया भवति। यतोहि निबन्धमध्ये भवन्तः किं लिखन्ति तत्र कोऽपि ज्ञातुं न पारयति। भवतः भावं यत् अस्ति तदेव भावमेव परीक्षकः पश्यति, अथवा तस्य चिन्तनं भिन्नम् अस्ति, एतदपि ज्ञातुं न पारयामः। अतः वक्तुं शक्नुमः एव, निबन्धात्मकपरीक्षा अपेक्षया वस्तुनिष्ठपरीक्षा एव विश्वसनीया भवति एव। अन्य सर्वत्र पश्यन्तु, लिखितभाषणपरीक्षा, लिखितपरीक्षा एत्रापि न विश्वासयोग्य भवति। यतोहि भवतः भावं कदाचित् परीक्षकः अवगन्तुं न शक्नोति। भवान् यद् वक्तुम् इच्छति, भवतः भाषाशैली या अस्ति तद् कदाचित् परीक्षकः न जानाति। अतः इदानीं सर्वत्र चयनपरीक्षा इत्युक्ते केवलं वस्तुनिष्ठपरीक्षा एव भवति, यतोहि एतस्याः अङ्कः, एतस्याः परिणामः विश्वासयोग्यः भवति। परवर्ती प्रश्नं पश्यन्तु, भाषाशिक्षणस्य तृतीयं कौशलं भवति। अत्यन्तसरलः प्रश्नः अस्ति, 4 विकल्पाः अपि सन्ति, लेखः, भाषणं, श्रवणं, पठनं। पश्यन्तु, एतद् भाषाशिक्षणस्य एव कश्चन क्रमः अस्ति। अस्माकम् ऊर्ध्वगतिं प्राप्तुं भाषां प्रारम्भिकसमये श्रवणं, द्वितीये भाषणं, तृतीये पठनं, चतुर्थे लेखनं। यदि अनया गत्या गच्छामः चेत् अस्माकं भाषा ऊर्ध्वगतिं प्रति गच्छति। यथा मातृभाषा इति वक्तुं शक्नुमः। मातृभाषाद्वारा अस्माकं मातृभाषामध्ये दक्षता अस्ति। तस्य कारणं किमस्ति? प्रारम्भिकसमये मातृभाषां श्रुतवन्तः, द्वितीये उक्तवन्तः, तृतीय मातृभाषां पठितवन्तः, चतुर्थे लिखितवन्तः। अतः मातृभाषाक्षेत्रे अस्माकं दक्षता अस्ति, अस्माकं ऊर्ध्वगतिमेव गमनं भवति। किन्तु आङ्ग्लभाषा भवतु, पुनश्च संस्कृतभाषा भवतु, एतासु भाषासु अस्माकं तथा दक्षता नास्ति। कारणं किम् अस्ति? प्रारम्भिकसमये आङ्ग्लभाषां AB एतद्वर्णस्य लेखनकार्यं वयं प्रारम्भं कुर्मः, अनन्तरं पुस्तकस्य पठनं कुर्मः, कदाचित् भाषणरूपेण अपि तस्य व्यवहारं कुर्मः, अन्ते गत्वा श्रवणं भवति। यतोहि परिवेशे अस्मात् तथा तादृशपरिवेशः नास्ति, अतः श्रवणं तस्य न भवति। श्रवणं नास्ति, अतः भाषणमपि न भवति। अतः प्रारम्भिकसमये लेखनकार्यस्य प्रारम्भं भवति। अतः चिन्तयामि ज्ञातवन्तः इति। प्रारम्भिकसमये श्रवणं, द्वितीये भाषणं, तृतीये पठनं, चतुर्थे लेखनम्, एषः क्रमः एव समीचीनः भवति। अतः अत्र सम्यक् उत्तरं किं भवति? भाषाशिक्षणस्य तृतीयं कौशलम् अस्माकं भवति पठनम् इति। परवर्ती प्रश्नं पश्यन्तु। परवर्ती प्रश्नः अस्ति, अवरोह पद्धत्याम् अधस्तनेषु किं नास्ति? एषा एका मनोवैज्ञानिकी पद्धति अध्यापकस्य कार्यं सरलीं करोति, छात्राणां स्मरणशक्तिं वर्धयति, छात्राः सक्रियाः भवन्ति।
चत्वारविकल्पाः सन्ति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अपरोः पद्धत्याम् अधस्तनेषु किं नास्ति? अपरोः पद्धतिविषये किञ्चित् स्पष्टतां करोमि। यतोहि व्याकरणशिक्षणाय एव अपरोः पद्धतिः प्रचलति। व्याकरणपाठने पद्धतिद्वयम् अस्माकं समग्रभारते अथवा उत्कले एव प्रचलति। अखिलभारते भवतु अथवा उत्कले पद्धतिद्वयं चलति। एका अस्ति आरोह पद्धतिः, अन्य एका पद्धतिः अस्ति अपरोह पद्धतिः। एते पद्धत्युः एव अस्माकम् उत्कले व्याकरणशिक्षादानं प्रचलति एव। एतस्य पद्धत्याः यः आविष्कारं करोति सः भवति अरस्तु महोदयः एव। आरोह पद्धतिविषये किञ्चित् स्पष्टतां करोमि। आरोह पद्धतिद्वारा प्रारम्भिकसमये उदाहरणानि भवन्ति, तदनन्तरमेव निरीक्षणं भवति, पुनश्च नियमनिर्धारणं भवति, अनन्तरमेव परीक्षणम् अथवा मूल्याङ्कनं यद् भवति तत् चलति। किन्तु अवरोह पद्धत्यां प्रारम्भिकसमये नियमः आगच्छति, तदुपरान्तं स्पष्टीकरणं नियमस्य भवति, पुनश्च प्रयोगप्रदर्शनमिति उदाहरणम् आगच्छति, अन्ते पुनः परीक्षणम् अथवा निरीक्षणं यदस्ति तत् प्रचलति एव। अतः अत्र प्रश्नः अवरोह पद्धतितः अस्ति एव। अवरोह पद्धत्यां कः सम्यक् नियमः नास्ति इति प्रश्नं करोति एव। किं नास्ति? ऐसा मनोविज्ञानिक पद्धति वा? न, अवरोह पद्धति मनोविज्ञानिकी पद्धति नास्ति। यतोहि एषा एक अमनोवैज्ञानिकी पद्धति भवति। मनोविज्ञानिकी पद्धति आरोह पद्धति भवति। अतः अत्र सम्यक् उत्तरं एतद् न भवति एव। सम्यक् उत्तरम् अस्ति एव, एतद् विकल्पः अत्र न आगच्छति एव। परवर्तिकार्ये अध्यापकस्य कार्यं सरलीं करोति, सत्यमेव। यतोहि नियमविषये प्रारम्भिकसमये वक्तव्यम् अस्ति, अतः अध्यापकस्य कार्यमपि सरलं भवति। अत्रापि संशयः नास्ति। तृतीय अस्ति छात्राणां स्मरणशक्तिं वर्धयति। प्रारम्भिकसमये नियमः आगच्छति, अतः छात्राः तं वाक्यमेव श्रुत्वा स्मरणे स्थापयन्ति। अतः अयमपि तस्य गुणः एव भवति। छात्राणां सक्रियाः भवन्ति, यतोहि अत्र किं भवति, शिक्षकस्य वार्तालापः चलति, नाम शिक्षकः नियमः वदति, छात्रः अपि नियमस्य स्मरणं करोति, अतः छात्राः अपि सक्रियाः भवन्ति। तत् एते त्रयः तस्य गुणाः सन्ति। एका नाम अत्र अशुद्धं विकल्पं भवति, तदेव भवति एषा मनोवैज्ञानिकी पद्धतिः। सत्यमिदं यत् एतद् अस्माकम् एकं मनोवैज्ञानिकी पद्धतिः भवति। यतोहि अत्र रटनक्रियायाः कार्यम् अधिकं प्रचलति, अतः एषा मनोवैज्ञानिकी पद्धतिः वर्तते एव। परवर्ती प्रश्नं पश्यन्तु। प्रश्नोत्तरमाध्यमेन श्लोकस्य अध्यापनं भवति चेत् का? यदि प्रश्नोत्तरद्वारा यदि वयं श्लोकस्य अध्यापनं कारयामः चेत् सा का पद्धतिः अस्ति? दण्डान्वय, खण्डान्वय, प्रत्यक्ष अनुवाद। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवति? प्रश्नोत्तरमाध्यमेन यदि वयं श्लोकस्य अन्वयं पाठयामः वा श्लोकं पाठयामः तर्हि सा का पद्धतिः? अन्वयपद्धतिसम्पर्कात् अस्ति। सामान्यरूपेण अन्वयपद्धतिविषये चर्चां कुर्मः। अन्वयपद्धतिः जानीमः एव, द्विविधम्। एकमस्ति अस्माकं दण्डान्वयः, अपरम् एकमस्ति खण्डान्वयः। तत्र अन्वयपद्धतिमध्ये दण्डान्वयविषये सामान्यरूपेण पश्यन्तु। विद्यमानं प्रधानवाक्यं प्रारम्भिकसमये अन्वेषणीयम्। अन्वयपद्धतिः नाम प्रारम्भिकसमये प्रधानवाक्यं पश्यन्तु। प्रधानवाक्यस्य अन्वेषणात् अनन्तरं कर्ता, कर्म, क्रियादीनां ज्ञानस्य आवश्यकम्। इदानीं प्रधानवाक्यस्य अन्वेषणम् अभवत्, सम्प्रति अत्र कर्ता कः अस्ति पश्यतु, कर्मपदं कः अस्ति पश्यतु, क्रियादीनां ज्ञानम् अनन्तरमेव एतेषां विषये पश्यतु एव। अनन्तरं क्रियाविशेषणानि अव्ययानि च योजनीयानि। प्रारम्भिकसमये कर्ता, क्रिया, कर्म, अनन्तरमेव क्रियाविशेषणानि अव्ययपदानाम् एव योजनीयमेव। इत्युक्ते गद्यरूपेण लेखनम् एव भवति दण्डान्वयः साक्षात् एव। खण्डान्वयः प्रश्नोत्तरविधेः एकम् अङ्गं भवति। अस्मिन् विधौ प्रश्नः पाठ्यस्य उपरि एव आधारिताः भवन्ति। अत्र किं भवति, खण्डान्वयपद्धतिमध्ये ये प्रश्नाः भवन्ति ते नाम अत्र कथं पाठनीयं नाम पाठ्यविषय अन्तर्गतः एव प्रश्नोत्तरद्वारा एव पाठनीयमेव। अत्रापि ये प्रश्नाः अपि भवन्ति ते प्रश्नाः अपि पाठस्य अन्तर्गतः एव भवन्ति एव। इदानीं पश्यन्तु, प्रश्नोत्तरमाध्यमेन श्लोकस्य अध्यापनं भवति चेत् सा पद्धतिः अस्ति खण्डान्वयपद्धतिः। तो खण्डान्वयपद्धतिद्वारा एव अस्माकं शिक्षणकार्यं चलति। यथा विद्या ददाति विनयम् इति प्रश्नमस्ति चेत् विद्या किं ददाति इति प्रश्नं भवति, का विनयं ददाति इति अपि प्रश्नं भवति। अत्र समीचीनम् उत्तरं भवति, नाम विद्या इति आगच्छति। अतः एतादृशी पद्धतिः उच्यते एव खण्डान्वयपद्धतिः इति। नाम पद्धतिद्वयमेव अन्वयपद्धतिः पद्यशिक्षणाय। एकमस्ति दण्डान्वयः, अन्यमेकमस्ति खण्डान्वयः। खण्डान्वयद्वारा वयं प्रश्नोत्तरद्वारा यत् पाठयामः तद् भवति खण्डान्वयः। दण्डान्वयः नाम तद् गद्यरूपेण स्थापनीयम् इति भवति एव। अग्रे गच्छामः। कस्यां परीक्षायां छात्रः स्वीयान् भावान् स्वेच्छया प्रकटयितुं शक्यते? नाम कस्यां परीक्षायां, कीदृशी परीक्षा सा अस्ति, यस्यां परीक्षायां छात्रः स्वभावं स्वेच्छया प्रकटयितुं शक्नोति एव। वस्तुनिष्ठपरीक्षा,
मौखिकपरीक्षा, शलाकापरीक्षा, लिखितनिबन्धपरीक्षा। छात्र यत् चिन्तयन्ति तदेव प्रकाशयितुं छात्र इच्छति, तादृशी व्यवस्था कुत्र वर्तते? सम्यक् उत्तरं भवति। पश्यन्तु, वस्तुनिष्ठपरीक्षा तु न भवति, यतो हि तत्र पूर्वात् एव विकल्पाः भवन्ति, अतः सविकल्पः न भवति एव। तथैव मौखिकपरीक्षां पश्यन्तु, मौखिकपरीक्षायाम् अपि तथैव व्यवस्था भवति, यतोहि तत्र स्वल्पः कालः अपि निर्धारितः भवति। कदाचित् शिक्षकः भवति, हा भवान् एतावत् भवतु एव, कदाचित् तस्य नाम तस्य भाषणकाले यः साक्षात्कारः स्वीकरोति स मध्ये बाधां ददाति, अतः वस्तुनिष्ठ न भवति, पुनश्च मौखिकमपि न भवति, शलाका अपि न भवति। सम्यक् विकल्पः अत्र भवति लिखितनिबन्धपरीक्षा। परीक्षासम्पर्के पूर्वमेव स्पष्टतां कृतवान्, अत्र सम्यक् विकल्पः भवति लिखितनिबन्धपरीक्षायाम्। अत्र लिखति एव निबन्धरूपेण, अतः मनसि यत् किमपि अस्ति तस्य प्रकाशनमेव सः निबन्धरूपेण एव करोति। तत्र यथा वयमपि शिक्षाशास्त्रे मध्ये भवतु, PG मध्ये भवतु, आचार्यसमये यत्किमपि चिन्तनम् अस्माकम् आसीत् तदेव वयम् उपस्थापयामः। कथम् अस्माकम् आसीत् इत्युक्ते निबन्धरूपेण एव आसीत् एव, लिखितनिबन्धरूपेण एतेषाम् उपस्थापनं वयं कृतवन्तः। यत्किमपि मनसि आगच्छति, 10 पृष्ठः भवतु, 5 पृष्ठः भवतु, तत्र निर्धारितं न आसीत्, यत्किमपि तत्र स्थापयन्तु। परवर्ती प्रश्नं पश्यन्तु, कदा पूर्णपाठ्यक्रमस्य अध्ययनस्य आवश्यकता नास्ति? सम्पूर्णपाठ्यक्रमस्य अध्ययनस्य कदा आवश्यकता न भवति? निबन्धप्रश्नाः सर्वे भवन्ति चेत्, वस्तुनिष्ठप्रश्नाः सर्वे भवन्ति चेत्, मौखिकप्रश्नाः सर्वे भवन्ति चेत् उपयुक्तेषु किमपि न। अत्र समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कस्मिन् स्थाने सम्पूर्णपाठ्यक्रमस्य अध्ययनस्य आवश्यकता नास्ति? अत्र सम्यक् विकल्पः भवन्ति, निबन्धप्रश्नाः सर्वे भवन्ति चेत्, प्रथमः विकल्पः एव। पश्यन्तु, यथा अस्माकं काले यथा एकं मध्ये मध्ये मिमिस् आगच्छति, बाल्यकाले छात्राः सम्पूर्णपुस्तकस्य रटनं कुर्वन्ति, +2 मध्ये पाठद्वयं त्यजन्ति, +3 मध्ये भागं भागं कुर्वन्ति, भवान् अर्धं पठतु, अहम् अर्धं पठामि। यदा आचार्यं प्रति आगच्छन्ति तस्मिन् समये ते केवलं विगतवर्षस्य प्रश्नानामेव रटनं कुर्वन्ति, अभ्यासं कुर्वन्ति। कथनस्य अभिप्रायः अस्ति, यदि सर्वे प्रश्नाः यदि निबन्धयुक्ताः भवन्ति चेत् किं भवति, वयमपि शिक्षाशास्त्री मध्ये भवतु अथवा आचार्यकाले भवतु सम्पूर्णपाठस्य अध्ययनं न कृतवन्तः। विगतवर्षे एतस्मात् सन्दर्भात् अयं प्रश्नः आसीत्, अस्मिन् सन्दर्भे कीदृशः प्रश्नः भविष्यति, एवं विचिन्त्य तस्य नाम प्रश्नस्य अभ्यासं कृतवन्तः, येन एव अस्माकम् उत्तम अङ्कान् अपि अभवत् एव, तदपि त्यजामः एव। अत्र सम्यक् उत्तरं भवति, सम्पूर्णपाठ्यक्रमस्य अध्ययनस्य कदा आवश्यकता नास्ति, यदि सर्वे प्रश्नाः निबन्धयुक्ताः भवन्ति तर्हि पाठस्य पठनस्य आवश्यकता नास्ति। किन्तु वस्तुनिष्ठः भवति चेत्, यथा इदानीं पश्यन्तु, OSST अथवा CHT निमित्तं परीक्षा अस्ति, अतः वयं किं कुर्मः, सम्पूर्णं पाठं पठामः, सम्पूर्णं पुस्तकस्य रटनं कुर्मः। यतोहि कस्मात् कुतः एकः प्रश्नः समागमिष्यति कोऽपि न जानाति एव। अस्तु, परवर्ती प्रश्नं पश्यामः, केन छात्राणां शारीरिकमानसिकबौद्धिक अंशः ज्ञातुं शक्यते? परीक्षाद्वारा, शिक्षणद्वारा, पठनद्वारा, मूल्याङ्कनद्वारा। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। केन छात्राणां शारीरिकमानसिकबौद्धिक अंशं ज्ञातुं शक्यते एव? समीचीनं विकल्पं यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति मूल्याङ्कनद्वारा। मूल्याङ्कनद्वारा किं भवति, छात्राणां नाम शारीरिकविषये ज्ञातुं पारयामः, तेषां मानसिकचिन्तनं किमस्ति तदपि ज्ञातुं पारयामः, बौद्धिकज्ञानस्य विषये अपि ज्ञातुं पारयामः। अतः सम्यक् विकल्पः अस्ति मूल्याङ्कनद्वारा इति। यतोहि परीक्षाद्वारा छात्रस्य ज्ञानस्य आकलनं कर्तुं शक्नुमः, न तु तस्य शारीरिकमानसिकविषये। अतः एव विद्यालये एकं यदा प्रगतिपत्रम् आगच्छति, प्रोग्रेस् कार्ड् यदा आगच्छति, तत्र अङ्कानां विषये उपरि लिखितं भवति, अनन्तरं लिखितं भवति चित्राङ्कने सः कियत् दक्षः, सः भिन्नभिन्नविषये अपि लिखितं भवति। मम तु प्रायः चित्राङ्कन अन्यकार्यक्षेत्रे मम D इति एव आसीत् एव, अन्येषां किम् अस्ति तु न जानामि। तत्र मम शिक्षकः यः आसीत् सः बहुत्र मम C अथवा D इति एव स्थापितवान् एव। अस्तु, अतः अत्र किम् अस्ति, छात्राणां मानसिकबौद्धिकांशं केन ज्ञातुं पारयामः, मूल्याङ्कनद्वारा इति भवति। शिक्षणद्वारा छात्राणां व्यवहारे परिवर्तनं कर्तुं शक्नुमः, न तु शारीरिकमानसिकबौद्धिकांशं ज्ञातुं पारयामः। परवर्ती प्रश्नः अस्ति, अधस्तनेषु कः गद्यसम्पर्कितः न भवति? ब्रूतबन्धरहित, अपादपदसन्तानः, पादशून्यपदसंरचना। मित्राणि, अत्र 4 विकल्पाः सन्ति, तेषु 3 विकल्पाः एव पद्यपाठनसन्दर्भे एव अस्ति। यथा ब्रूतबन्धरहितम् इत्युक्ते तद् गद्यमेव भवति, ब्रूतम् इत्युक्ते छन्दम् इति उच्यते एव, छन्दहीनम् इत्युक्ते गद्यं नाम
गद्यमेव भवति। अत्र प्रश्नः अस्ति गद्यसम्पर्कित न भवति इत्युक्ते पद्यसन्दर्भीय अस्ति एव। अपादपदसन्तानः इत्युक्ते एतदपि किम् अस्ति नाम गद्यसम्पर्कित एव अस्ति। पादशून्यपदसंरचना इत्युक्ते पादानां शून्यं श्लोके 4 पादाः भवन्ति एव। पादशून्यपदसंरचना इत्युक्ते वाक्यानां रचना एतदपि गद्ययुक्तमेव अस्ति। अतः सम्यक् उत्तरम् अत्र भवति ब्रूतबन्धः इति। ब्रूतबन्धः इत्युक्ते छन्दयुक्तम् इति। छन्दयुक्तं पद्यं भवति। अतः सम्यक् विकल्पः अत्र भवति ब्रूतबन्धः इति। परवर्ती प्रश्नं पश्यन्तु। परीक्षणमूल्याङ्कनयोः कः समीचीनभेदः? परीक्षण एकः विषयः अस्ति परीक्षण इति, अन्य एकः विषयः भवति मूल्याङ्कन। एतयोः मध्ये कः प्रभेदः इति प्रश्नं करोति एव। परीक्षणमूल्याङ्कनयोः मध्ये कः प्रभेदः अस्ति? समीचीनप्रभेदः। मूल्याङ्कनेन अंशतया परीक्षणेन पूर्णतया छात्रव्यक्तित्वं मापयितुं शक्यते, अथवा परीक्षणमूल्याङ्कनयोः भेदः एव नास्ति। परीक्षणेन अंशतया मूल्याङ्कनेन पूर्णतया छात्रव्यक्तित्वं मापयितुं शक्यते। परीक्षणेन पूर्णतया मूल्याङ्कनेन न अंशतया छात्रव्यक्तित्वं मापयितुं शक्यते। समीचीनं विकल्पं यदि पश्यामः चेत् अत्र सम्यक् विकल्पः भवति परीक्षणेन अंशतया। मूल्याङ्कनस्य भागः अस्ति परीक्षणं। परीक्षणेन ज्ञानस्य आकलनं कर्तुं शक्नुमः, किन्तु मूल्याङ्कनेन छात्रस्य शारीरिक बौद्धिक मानसिकस्तरे सः कियत् सुदृढः अस्ति तद् ज्ञातुं पारयामः। अतः परीक्षणेन अंशतया मूल्याङ्कनेन पूर्णतया छात्रव्यक्तित्वं मापयितुं शक्नुमः एव। अतः कथनस्य अभिप्रायः मूल्याङ्कनद्वारा छात्रस्य सम्पूर्ण आकलनं भवति। परीक्षणेन केवलं ज्ञानस्य एव परिकल्पनां भवति, सः कियत् पठितवान् कियत् अधीतवान् इत्येषु विषयेषु। परवर्ती विषये पश्यन्तु, प्रश्नं पश्यन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखः भवेत्। एवम् एतस्य अवगमनार्थं वयं लिखामः यत् सर्वे सुखिनः भवन्तु, सर्वे निरामया सन्तु। एतत् का पद्धतिः? एतद् नाम पाठनाय वयं किं कुर्मः, सम्पूर्णं श्लोकस्य अर्थं लिखितवन्तः सरलसंस्कृतेन। एषा का पद्धतिः अस्ति? गद्यरूपेण स्थापितवन्तः। एषा का पद्धतिः अस्ति? दण्डान्वय, प्रत्यक्ष, खण्डान्वय, परम्परा। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव। एषा पद्धतिः भवति दण्डान्वयपद्धतिः। दण्डरूपेण एव स्थापितवन्तः, अतः सम्यक् विकल्पः अस्ति अत्र दण्डान्वयपद्धतिः। खण्डान्वयपद्धत्यां व्याकरणगत नाम प्रश्नोत्तरमाध्यमेन प्रचलति। यथा सर्वे भवन्तु सुखिनः अस्ति, अत्र प्रश्नम् आगच्छति के सुखिनः भवन्तु, अथवा सर्वे कथं भवन्तु, सर्वे कीदृशः सन्तु। एवं प्रकारेण प्रश्नोत्तरम् आगच्छति चेत् तत्र भवति खण्डान्वयः। प्रत्यक्ष तु एव गद्यशिक्षणे प्रचलति एव। परवर्ती प्रश्नः अस्ति। अध्यापकः नियमं कथयति, तदनु उदाहरणानि प्रदर्श्य उक्तनियमान् वदति। अत्र का पद्धतिः? प्रारम्भिकसमये नियमं वदति, तदुपरान्त एव उदाहरणं प्रति आगच्छति। एषा पद्धतिः का अस्ति एव। अन्वयपद्धतिः तु न भवति, यतोहि अन्वयपद्धतिः नाम पद्यशिक्षणे प्रचलति। अवरोहपद्धतिः एव अत्र सम्यक् विकल्पः भवति, यतोहि प्रत्यक्षपद्धतिः गद्यशिक्षणे चलति, आरोहपद्धत्यां प्रारम्भिकसमये एव उदाहरणम् आगच्छति। अतः अयं विकल्पः अपि न भवति। अतः सम्यक् विकल्पः अत्र भवति अवरोहपद्धतिः इति। अवरोहपद्धत्यामेव प्रारम्भिकसमये नियमः आगच्छति, तदुपरान्त एव उदाहरणं गच्छति एव। परवर्ती प्रश्नः अस्ति। वाक्यं रसात्मकं काव्यम्, अत्र अधस्तनेषु किं भवति? वाक्यं रसात्मकं काव्यम्, अतस्य अर्थोपबोधनाय किम् अत्र सम्यक् भवति? लक्ष्यम् अनुलक्षणस्य प्रकल्पनमेव यत्र सम्यक् विकल्पः भवति एव। परवर्ती प्रश्नः अस्ति। अधुना कया पद्धत्या संस्कृतशिक्षणं प्रचलति? इदानीन्तनशिक्षणप्रक्रियामेव पश्यन्तु। इदानीं महाविद्यालयेषु विद्यालयेषु कया पद्धतिः चलति? केवलम् अस्माकम् उत्कल इति न, समग्रभारते व्याकरण अनुवादपद्धत्या एव अधिकाधिकशिक्षणं प्रचलति। केषुचित् स्थानेषु एव प्रत्यक्ष चलति, केवलं संस्कृतभारत्या सम्भाषणेषु एव प्रत्यक्षपद्धत्या प्रयोगो भवति। अन्यथा सम्पूर्ण अखिलभारते भवन्तः यदि पश्यन्ति चेत् व्याकरण अनुवादपद्धतिद्वारा एव शिक्षणकार्यम् अस्माकं प्रचलति एव, अत्र संशयः एव नास्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। कुत्र शब्दानाम् उत्पत्तिरूपविकासः, वाक्यानां संरचना प्रभृतीनां विषयाणां विवेचनं क्रियते? नाम कस्मिन् स्थाने एतेषां विषये वर्णनं भवति? संस्कृते, भाषायां, विज्ञाने, भाषाविज्ञाने। सम्यक् विकल्पः अत्र अस्ति भाषाविज्ञाने इति। यतोहि भाषाविज्ञाने एव शब्दानाम् उत्पत्तिविषये वर्णनं भवति, रूपाणां विकासविषये वर्णनं भवति, वाक्यानां रचनाविषये वर्णनं भवति। अतः सम्यक् विकल्पः अत्र भवति भाषाविज्ञाने इति। परवर्ती प्रश्नं पश्यन्तु। कः कक्षायां मौनवाचनं करोति? मौनवाचनसम्पर्कीय प्रश्नः एव वर्तते एव।
कक्षासु मौनवाचनं कः करोति? अस्माकं शिक्षणसोपानं किञ्चिदेकवारं स्मारयामि प्रत्यक्षपद्धति अनुगुणं। तत्र प्रारम्भिकसमये समागच्छति अस्माकं प्रस्तावना, उपस्थापना, प्रस्तुतीकरणम् अथवा प्रयोगः इति। एवं प्रकारेण त्रयः सन्ति एव। अनन्तरं तत्रापि पुनश्च प्रयोगे आगच्छति प्रारम्भिकसमये आदर्शवाचनम्, अनुवाचनम्, एवं प्रकारेण श्रुतिसंशोधनं, काठिन्यनिवारणम्, एवं प्रकारेण विषयस्पष्टीकरणम्, एवं प्रकारेण अन्यविधयः सन्ति एव। किन्तु मौनवाचनं तत्र कः करोति? शिक्षकः अथवा शिक्षकः, छात्रः च, छात्रः कोऽपि न। सम्यक् विकल्पः अत्र भवति छात्रः इति। यतोहि छात्रः एव कक्षासु मौनवाचनं करोति, शिक्षकः तु आदर्शवाचनं करोति। अनुवाचनमपि छात्रद्वारा एव भवति। परवर्ती प्रश्नं प्रति गच्छन्तु। अधस्तनेषु किं संस्कृतशिक्षणस्य सामान्यम् उद्देश्यं न भवति? संस्कृतशिक्षणस्य सामान्यम् उद्देश्यं किं नास्ति इति पृच्छति एव। भाषातत्त्वानां ज्ञानं, भाषणं लेखनं च, छात्राणां शब्दज्ञानस्य अभिवर्धनं, कल्पनाशक्तेः विकासः। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव भाषातत्त्वानां ज्ञानम् एव। भाषातत्त्वानां ज्ञानं, भाषायां के सन्ति, अस्य व्याकरणं कियत् समृद्धम् अस्ति, एतत् साहित्यं कियत् समृद्धं भवति, एतत् शब्दः सर्वम् आगच्छति भाषातत्त्वानां मध्ये एव आगच्छति। किन्तु भाषणं लेखनं सामान्य उद्देश्यम् अस्माकम् अस्ति। सः भाषणदक्षः भवतु, लेखनकार्ये अपि दक्षः भवतु। शब्दज्ञानस्य अभिवर्धनं तदपि अस्माकम् एकं लक्ष्यं भवति। अतः एतद्द्वयं तु न भवति एव, यतोहि सामान्य उद्देश्यानि सन्ति एव। कल्पनाशक्तेः विकासे एतदपि अस्माकं सामान्यलक्ष्यं भवति, किन्तु विशिष्टलक्ष्यं भवति भाषातत्त्वानां ज्ञानम् इति। परवर्ती प्रश्नं पश्यन्तु। सम्पूर्णपाठस्य सारांशः, पुनरावृत्ति, शब्दार्थः, विवेचनं च यस्मिन् सोपाने भवति तद् किं भवति? सम्पूर्णपाठस्य सारांशं वदामः, पुनश्च पुनरावृत्तिं कुर्मः, शब्द अर्थस्य विवेचनमपि कुर्मः, यस्मिन् सोपाने भवति तद् किं भवति? प्रस्तुतीकरणं, सामान्यीकरणं, प्रस्तावना, प्रयोग अनुप्रयोगः इति। किञ्चित् स्पष्टतां करोमि एतस्मिन् विषये। पूर्वमपि अहम् उक्तवान् एव सोपानत्रयं विषये, किन्तु तत्रापि तृतीयसोपाने अपि किञ्चित् नाम तत्र विश्लेषणमपि भवति एव। प्रस्तुतीकरणं पुनश्च प्रयोग अनुप्रयोगः एव। प्रस्तावना प्रारम्भिकसमये आगच्छति। अतः सम्यक् उत्तरं भवन्तः ज्ञातवन्तः इति चिन्तयामि। सामान्यीकरणम् अत्र भवति, यतोहि प्रयोग अनुप्रयोगे एव सामान्यीकरणम् इति एकं भागं भवति। यत्र शिक्षकः किं करोति? शब्दस्य अर्थं वदति, इत्युक्ते काठिन्यनिवारणं तत्र कारयति, पुनरावृत्ति प्रश्नान् पृच्छति, विषयस्य सारांशं वदति, सामान्यं करोति, विषयं लघु करोति एव। अन्तिमसोपाने एव तदस्ति, मूल्याङ्कनात् पूर्वं भवति। सम्पूर्णविषयस्य सारांशं वयं वदामः, प्रत्येकस्य कष्टशब्दस्य अर्थमपि सूचयामः। अतः एतदस्ति सामान्यीकरणे एव आगच्छति एव। सम्पूर्णविषयस्य सारांशं सामान्यं कृतवन्तः एव। परवर्ती प्रश्नं पश्यामः। खण्डान्वयपद्धत्याः क्रियाणां ज्ञानाय अधस्तनेषु कः प्रश्नः समीचीनः? खण्डान्वयपद्धत्यां क्रियाणां ज्ञानाय, अहं पूर्वम् एतस्य वीडियो निर्माणकाले कर्ता इति धिया एतस्य प्रश्नस्य उत्तरम् अशुद्धम् उक्तवान्। क्रियाणां ज्ञानाय, क्रियायाः ज्ञाननिमित्तम् अधस्तनेषु कः प्रश्नः समीचीनः? कुतः आगच्छति, कः करोति, किमर्थं गच्छति, किं करोति? सम्यक् विकल्पं पश्यन्ति चेत् अत्र समुचितविकल्पः भवति किं करोति इति। नाम क्रियायाः ज्ञानार्थं किं करोति इति प्रष्टव्यमेव। किं करोति? स भोजनं करोति, इत्युक्ते भोजनक्रियासम्पर्के वयं ज्ञातवन्तः। कः करोति इत्युक्ते कर्ताविषये ज्ञानं भवति। अतः सम्यक् विकल्पः अत्र अस्ति किं करोति इति। परवर्ती प्रश्नं पश्यन्तु। भारतीयशैक्षिक इतिहासे कदा महत् परिवर्तनं जातम्? ऊनविंशशताब्द्याम्, अष्टादशशताब्द्यां, सप्तदशशताब्द्यां, षोडशशताब्द्याम्। अत्र सम्यक् विकल्पं यदि पश्यामः चेत् अत्र अष्टादशशताब्द्याम् एव सम्यक् विकल्पः भवति। यतोहि तस्मिन् समये भारतस्य शिक्षा इतिहासे, शैक्षिक इतिहासे महत् परिवर्तनम् अभवत् एव। मेकालशिक्षायाः आरम्भं भवति, व्याकरण अनुवादपद्धत्या प्रारम्भः भवति, ट्रान्स्लेशन् मेथड् आगच्छति। आङ्ग्लजनाः भारते स्वस्य शिक्षाव्यवस्थां प्रचलयितुम् इच्छन्ति। अतः वदामः चेत् अष्टादशशताब्द्याम् एव भारतीयशिक्षाक्षेत्रे महत् परिवर्तनं जातमेव। परवर्ती प्रश्नं पश्यन्तु। संस्कृत अत्र सामान्य टङ्कणदोषः जातः एव। संस्कृतं संस्कृतभाषामाध्यमेन अध्यापनं नाम किम्? संस्कृतं यदि संस्कृतेन पाठयामः तर्हि सा का पद्धतिः? यथा अहम् इदानीं पाठयामि, संस्कृतं संस्कृतेनैव बोधयामि। केचन वदन्ति मातृभाषायाः प्रयोगं कुर्वन्तु, तथापि अहं सरलसंस्कृतेन वदामि एव। सरलसंस्कृतं रोचते अथवा न रोचते किञ्चित् भवन्तः अपि एकवारं कमेण्ट् बाक्स् मध्ये सूचयन्तु। मातृभाषा अनुवादः आवश्यकी वा? संस्कृतं संस्कृतभाषामाध्यमेन अध्यापनं नाम किम्? परम्परापद्धति, अन्वयपद्धति, व्याकरण अनुवादपद्धति, प्रत्यक्षपद्धति।
समीचीनम् उत्तरम् अत्र पश्यामः चेत् संस्कृतं संस्कृतेन पाठनीयं नाम प्रत्यक्षपद्धति डैरेक्ट् मेथड् भवति एव। संस्कृतभारत्या सम्भाषणवर्गेषु अन्तः द्रष्टुम् अर्हन्ति सम्पूर्णं दिनमेव तेषां संस्कृतेनैव चलति। परवर्ती प्रश्नं पश्यन्तु। कस्यां पद्धत्यां प्रथमतः उदाहरणानि प्रस्तुत्य अनन्तरं नियमनिर्धारणं भवति। कस्यां पद्धत्यां प्रारम्भिकसमये नियमः नाम उदाहरणम् आगच्छति अनन्तरं नियमः। सम्यक् विकल्प आरोह पद्धत्यामेव। यतो अवरोह पद्धत्यां प्रारम्भिकसमये नियमः तदनन्तरमेव उदाहरणं, किन्तु अत्र प्रारम्भिकसमये उदाहरणं तदुपरान्त एव नियमः आगच्छति। सम्यक् विकल्प अत्र आरोह पद्धतिः इति भवति एव। पूर्वमेव स्पष्टतां कृतवान् आरोह अवरोह विषये एव। प्राचीनकाले शिक्षायाः मुख्यम् उद्देश्यं किम् आसीत्? पूर्वे अस्माकं शिक्षायाः मुख्यम् उद्देश्यं किम् आसीत्? अत्र प्रश्नम् एवमस्ति। जीविकार्जनं, रसानुभूतेः सम्पादनं, पुरुषार्थचतुष्टयं सम्पादनं, शुद्धम् उच्चारणं। जीविकार्जनम् इदानीन्तन जनानाम् एव लक्ष्यम् अस्ति जीविकार्जनम् इति। भाषां पठामः इदानीं भवन्तः एतद् वीडियो पश्यन्ति किमर्थं नाम OSSTD अथवा CHD निमित्तम्। अतः प्राचीनकाले अस्माकम् एतत् लक्ष्यं न आसीत् एव, जीविकार्जनम् अस्माकं लक्ष्यं नास्ति। इदानीन्तनजनानां लक्ष्यमस्ति रसानुभूतिसम्पादनं, पद्यशिक्षणस्य एव एतद् उद्देश्यं भवति, रसानुभूतिप्राप्ति इति। अतः सम्यक् उत्तरम् अत्र विकल्पः अत्र भवति पुरुषार्थचतुष्टयं सम्पादनार्थं। पुरुषार्थचतुष्टयं प्राप्तिनिमित्तमेव पूर्वे जनाः नाम शिक्षणम् एव अथवा शिक्षाग्रहणं कुर्वन्तः आसन्। परवर्ती प्रश्नं पश्यन्तु। ध्वनिरूपे स्थितानां भाषाणाम् अवतारणं किं भवति? एतत् पश्यन्तु, अत्यन्तं महत्त्वपूर्णप्रश्नः। प्रश्नस्य उत्तरम् अहम् अशुद्धम् उक्तवान् इति कश्चन अपि उक्तवान् एव कामेण्ट् मध्ये। पश्यन्तु, ध्वनिरूपे इदानीम् अहं यद् वदामि तदस्ति ध्वनिरूपेण अस्ति। ध्वनिरूपेण स्थितानां भाषाणाम् अवतारणं। ध्वनिरूपे अस्माकं यद् भाषणम् अस्ति तस्य अवतारणं किं भवति? ध्वनिरूपेण यद् भाषा अस्ति अस्माकं तस्य अवतारणं किम् अस्ति? पठनं, लेखनं, भाषणं, श्रवणं। यत् अहं वदामि तद् इदानीं यत्र उल्लिखितः अस्ति चेत् तद् किम् अस्ति? लेखनमेव अस्ति। ध्वनिरूपे स्थितानां भाषाणाम् अवतारणम् इत्युक्ते ध्वनिरूपेण या भाषाम् अहं वदामि तद् यदि अवतारणं कुत्रचित् भवति चेत् तद् किं भवति? लेखनमेव भवति एव। परवर्ती प्रश्नं पश्यन्तु। संस्कृतभाषा वैज्ञानिकी अस्ति, यत्र किं प्रमाणं? संस्कृतभाषा खलु विश्वभाषासु कम्प्यूटर् विधेः कृते अत्यन्तम् अधिकोपयुक्ता। सर्वे सन्तु निरामय इति कारणम् अस्ति। शब्दानां व्युत्पत्तिज्ञानम् अस्ति। अत्र विद्यया विन्दते अमृतम्, एतादृशज्ञानम् अस्ति। पश्यामः चेत् अत्र सम्यक् विकल्पः भवति संस्कृतभाषा खलु विश्वभाषासु कम्प्यूटर् विधेः कृते अधिकोपयुक्ता अस्ति। एतद् वाक्यं कः वदति? व्रिक्स् महोदय वदति। 1986 अथवा 7 तमे वर्षे एव एतस्मिन् विषये स्वस्य मतमेव परिप्रकाशयति। संस्कृतभाषा विश्वभाषासु अन्यतमा अथवा संस्कृतभाषा वैज्ञानिकी भाषा अस्ति। अत्र प्रमाणं किम् अस्ति? संस्कृतभाषा खलु विश्वभाषासु कम्प्यूटर् विधे एव उपयुक्ता अस्ति। परवर्ती प्रश्नः अस्ति। संस्कृतभाषायाः प्राचीनतमं समुपलब्धसाहित्यं किं भवति? संस्कृतभाषायाः पुरातनं साहित्यं किम् अस्ति इति प्रश्नं करोति एव। यजुर्वेदः, अथर्ववेदः, ऋग्वेदः, सामवेदः। समीचीनम् उत्तरम् अत्र भवति संस्कृतभाषायाः प्राचीनतमसमुपलब्धसाहित्यं भवति ऋग्वेदः इति। ऋग्वेदस्य रचनाकारः एव प्रारम्भिकः रचनाकारः भवति एव ब्रह्मदेवः एव। अतः अत्र समुचितम् उत्तरं भवति संस्कृतसाहित्यस्य प्राचीनतमसमुपलब्धसाहित्यं भवति ऋग्वेदः इति। इतोपि तत्रापि उल्लिखितः अस्ति यत् आदिपुरुषः कः इति अपि छान्दोग्य उपनिषदपि उल्लिखितः भवति। तत्र छान्दोग्य उपनिषदे उल्लिखितः अस्ति आदिपुरुषः कः? ब्रह्मदेवः इति। अस्तु, अग्रे गच्छामः। परवर्ती प्रश्नं। संस्कृतभाषा सर्वासाम् आर्यभाषाणां जननी। भाषा अस्माकं भारते द्विविधा अस्ति। एका अस्ति आर्या, अन्य एका अस्ति द्राविडा। द्राविडभाषाणाम् एषा अस्ति भगिनी, किन्तु आर्यभाषाणां जननी एव भवति। आर्यभाषा इत्युक्ते पूर्वीभाषा, पूर्व, पश्चिम, उत्तरीय। उत्तरक्षेत्रे का भाषा प्रचलति इत्युक्ते हिंदी भाषा। पुनश्च पूर्वभारते ओडिया, बंगाली, पुनश्च अहमिया इत्युक्ते असमिया भाषा, आर्यभाषा भवन्ति। पश्चिमभागीय भाषा इत्युक्ते महाराष्ट्रीय, मराठी, एताः भाषाः सन्ति एव। अतः आर्यभाषाणाम् एव एषा जननी अस्ति। परवर्ती प्रश्नं पश्यन्तु। कस्मिन् भाषाविज्ञाने भाषायां प्रयुक्तानां सर्वेषां तत्त्वानां पारस्परिके विशिष्टसन्दर्भे अध्ययनं क्रियते? प्रायोगिकभाषाविज्ञाने, संरचनात्मकभाषाविज्ञाने, वर्णात्मकभाषाविज्ञाने, तुलनात्मकभाषाविज्ञाने।
भाषामध्ये ये तत्त्वानि सन्ति तेषां ज्ञाननिमित्तं कीदृशं कीदृशं शास्त्रस्य अध्ययनं करणीयमेव, नाम प्रायोगिकभाषाविज्ञानम् इति सम्यक् उत्तरं भवति। अधस्तनेषु किं मौखिकरूपं भवति? एतेषु कः मौखिकरूपम् अस्ति? वाच्यक्रियायाः वर्णरूपं, यद् वदामः तस्य वर्णरूपं न एव। वाग्रूपं भावप्रकटनस्य अभावः, न वदामः चेत् कुतः आगमिष्यति वाक्यम्, एतदपि नास्ति। वर्णात्मकशब्दे भावानाम् अभिव्यक्ति, वर्णरूपेण वर्णरूपकशब्दद्वारा भावनानाम् अभिव्यक्ति, वर्णरूपेण यद् अस्ति तस्य भावनायाः अभिव्यक्तिः भवति, सम्यक् उत्तरमेव, मौखिकरूपम् अस्ति एव। परवर्ती प्रश्नं, लिखित अक्षराणां भाषितं रूपं किं भवति? लिखितरूपेण यद् अस्ति लिखित अक्षराणां भाषणं रूपं किम् अस्ति? तदस्ति पठनम् इति। यद् लिखितम् अस्ति, यथा अत्र लिखितम् अस्ति अ इति अहं वर्णं लिखामि, इ इति वर्णं लिखामि, एतद् लिखितम् अस्ति। एतस्य भाषणरूपेण यदि भवन्तः पठन्ति चेत् एतद् किम् अस्ति? पठनमेव भवत्येव। परवर्ती तु नास्ति एव, एतावदेव अद्यतनप्रश्नाः आसन्, येषां सम्पर्के अस्माकं चर्चा जाता एव। इदानीम् इतोपि एका कक्षा अस्ति, पुनः मिलामः मित्राणि आगामि सत्रे, तावत्पर्यन्तं विरमामि। तत्र व्याकरणसम्पर्के चर्चां कुर्मः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, नमस्कारः। नमस्कारः मित्राणि।